वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल मंगा, पद्मनाभ प्रिया अलमेल मंगा, पद्मोद्भवा पाहि अलमेल मंगा, पद्मालया पाहि अलमेल। विचर्षणिः यः पोता स पुनातु मां पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु मयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञियेमा पुनीतां बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मां येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्धयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण
आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमः स्वस्त्या वरुणः समीच्य यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। भद्रं दधातु ॐ शान्तिः शान्तिः शान्तिः। अथ वायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमानानागं रुद्रानागस्थाने स्वतेजसा भानि व्यवदातानागं रुद्रानागस्थाने स्वतेजसा भानि वासिकि वैद्युतानागं रुद्रानागस्थाने स्वतेजसा भानि रजतानागं रुद्रानागस्थाने स्वतेजसा भानि परुषानागं रुद्रानागस्थाने स्वतेजसा भानि श्यामानागं रुद्रानागस्थाने स्वतेजसा भानि कपिलानागं रुद्रानागस्थाने स्वतेजसा भानि अतिलोहितानागं रुद्रानागस्थाने स्वतेजसा भानि ऊर्ध्वानागं रुद्रानागस्थाने स्वतेजसा भानि अवपतन्तानागं रुद्रानागस्थाने स्वतेजसा भानि वैद्युतानागं रुद्रानागस्थाने स्वतेजसा भानि प्रभ्राजमानीनागं रुद्राणीनागस्थाने स्वतेजसा भानि यवदातीनागं रुद्राणीनागस्थाने स्वतेजसा भानि वासुकि वैद्युतीनागं रुद्राणीनागस्थाने स्वतेजसा भानि रजतानागं रुद्राणीनागस्थाने स्वतेजसा भानि परुषानागं रुद्राणीनागस्थाने स्वतेजसा भानि श्यामानागं रुद्राणीनागस्थाने स्वतेजसा भानि कपिलानागं रुद्राणीनागस्थाने स्वतेजसा भानि अतिलोहितीनागं रुद्राणीनागस्थाने स्वतेजसा भानि ऊर्ध्वानागं रुद्राणीनागस्थाने स्वतेजसा भानि अवपतन्तीनागं रुद्राणीनागस्थाने स्वतेजसा भानि वैद्युतीनागं रुद्राणीनागस्थाने स्वतेजसा भानि ॐ भूर्भुवः स्वः रूपाणि वो मिथुनं मानो मिथुनगं रेढ्वम् अथाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेजसा भानि जातवेदस उपदिश्यस्य स्थाने स्वतेजसा भानि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसा भानि अजिरा प्रभव उपदिश्यस्य स्थाने स्वतेजसा भानि वैश्वानरस्यापरदिश्यस्य स्थाने स्वतेजसा भानि तर्यापस उपदिश्यस्य स्थाने स्वतेजसा भानि पङ्क्तिराधस उदग्दिश्यस्य स्थाने स्वतेजसा भानि विसर्पिन उपदिश्यस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवः स्वः दिशो वो मिथुनं मानो मिथुनगं रेढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्य विसर्पी नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिश्य विषादी नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि शतक्रतविद्येते इन्द्रघोषा वो पशुभिः पुरस्तादुपदधताम् मनोजवसो वः पितृभिर्दक्षिणत उपदधताम् प्रचेता वो रुद्रैः पश्चादुपदधताम् विश्वकर्मा व आदित्यैरुत्तरत उपदधताम् त्वष्टावो रूपैरुपरिष्टादुपदधताम् संज्ञानं वः पश्चादिति
आदित्यः सर्वोऽग्निः पृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि एवाह्यग्ने एवाहि वायो एवाहि इन्द्र एवाहि पूषन् एवाहि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिया वायुवश्वरश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः पुत्रवत्वाय मे सुता अपाश्न्युष्टिमपारक्षः अपाश्न्युष्टिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितो हिता वज्रं देवीरजीतागिष्ट भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत भद्रं कर्णेभिष्णुनुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागं शतधाहि समाहितासो सहस्रधायसं शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः स्मृडीका सरस्वती माते व्योमसन्दृशी योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपनपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद
योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनूक्ता अपागं रसमुदयगं सन् सूर्ये शुक्रगं समाभृतम् अपागं रसस्य यो रसः तं वो गृह्णाम्युत्तममिति इमे वै लोका अपागं रसः ते मुष्मिन्नादित्ये समाभृताः जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयित्वा गुल्फदग्धम् पुष्करपर्णैः पुष्करदण्डैः पुष्करैष्टसग्गस्तीर्त्या तस्मिन् विहायसे अग्निं प्रणीयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्धस्म वा आहुः षण्डिलाः कमग्निञ्चिनुते सत्रियमग्निञ्चिन्वानः संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वानः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नाचिकेतमग्निञ्चिन्वानः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्रियमग्निञ्चिन्वानः ब्रह्म प्रत्यक्षेण कमग्निञ्चिनुते वैश्वसृजमग्निञ्चिन्वानः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुवाक्यमाशुमग्निञ्चिन्वानः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वान इति य एवासौ इतश्चामुतश्चाव्यतीपाति तमिति यो अग्नेर्मिथूया वेद मिथुनवान् भवति आपो वा अग्नेर्मिथूयाः मिथुनवान् भवति य एवं वेद आपो वा इदमासन् सलिलमेव स प्रजापतिरेकः पुष्करपर्णे समभवत् तस्यान्तर्मनसि कामः समवर्तत इदगं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेशाभ्यनूक्ता कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रतीष्या कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेद स तपोतप्यत स तपस्तप्त्वा शरीरमधूनुत तस्य यन्मागुं समासीत् ततो ऋणाः केतवो वातरशना ऋषय उदतिष्ठन् ये नखाः ते वैखानसाः ये बालाः ते बालखिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगं सर्पन्तं तमब्रवीत् मम वै त्वं मागुंसा समभूत् नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठत् तमब्रवीत् त्वं वै पूर्वगं समभूः त्वमिदं पूर्वः कुरुष्वेति स इत आदायापः अञ्जलिना पुरस्तादुपादधात् एवाह्येवेति तत आदित्य उदतिष्ठत् सा प्राचीदिके अथारुणः केतुर्दक्षिणत उपादधात् एवाह्यग्न इति ततो वा अग्निरुदतिष्ठत् सा दक्षिणादिक अथारुणः केतुः पश्चादुपादधात् एवाहि वायो इति ततो वायुरुदतिष्ठत् सा प्रतीचीदिक अथारुणः केतुरुत्तरत उपादधात् एवाहीन्द्रेति ततो वा इन्द्र उदतिष्ठत्
सोदीचीदिक् अथारुणः केतुर्मध्य उपादधात् एवाहि पूषन्निति ततो वै पूषोदतिष्ठत् सेयन्दिक् अथारुणः केतुरुपरिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्याः पितरः गन्धर्वाप्सरसश्चोदतिष्ठन् सोर्ध्वादिक् या विप्रुषो विपरापतन् ताभ्योऽसुरा रक्षागंसि पिशाचाश्चोदतिष्ठन् तस्मात्ते पराभवन् विप्रुभ्यो हि ते समभवन् तदेशाभ्यनूक्ता आपोह यद्बृहतीर्गर्भमायन् दक्षन् दधाना जनयन्ति स्वयम्भुम् तत इमेध्यसृज्यन्त सर्गाः अद्भ्यो वा इदगं समभूत् तस्मादिदगं सर्वं ब्रह्म स्वयम्भुविति तस्मादिदगं सर्वगं शिथिलमिवाध्रुवमिवाभवत् प्रजापतिर्वावतत् आत्मनात्मानं विधाय तदेवानुप्राविशत् तदेशाभ्यनूक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजातस्य आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा तदेवानुप्रविशति य एवं वेद चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागं रूपाणि मेघो विद्युत् स्तनयुत्नुर्वृष्टिः तान्येवावरुन्धे आतपति वर्ष्या गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवर्चस्या आपः मुखत एव ब्रह्मवर्चसमवरुन्धे तस्मान्मुखतो ब्रह्मवर्चसितरः कूप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तीर्गृह्णाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तीरिवोद्गतिरिव आकूजतिरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोर्ध ओजस्वितरः सम्भार्या गृह्णाति ता मध्य उपदधाति इयं वै सम्भार्याः अस्यामेव प्रतितिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असो वै पल्वल्याः अमुष्यामेव प्रतितिष्ठति दिक्षूपदधाति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्भ्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणाः केतवो वातरशना ऋषयो छिन्वन् तस्मादारुणकेतुकः तदेशाभ्यनूक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधाय समिति शतशश्चैव सहस्रशश्च प्रतितिष्ठति य एतमग्निञ्चिनुते य उचैनमेवं वेद जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयति अपागं सर्वत्वाय पुष्करपर्णगं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगं रुक्मः अमृतं पुरुषः तस्यैतत् कूर्ममुपदधाति अपामेव मेधमवरुन्धे अथो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्धिया इति वाय्वश्वारश्मिपतयः लोकं पृणच्छिद्रं पृण यास्तिस्रः परमजाः
इन्द्रघोषावो वसुभिरेवाह्येवेति पञ्चचितय उपदधाति पार्थोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं पृणयाद्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद अग्निं प्रणीयोपसमाधाय तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्धस्म वा आहुः शण्डिलाः कमग्निं चिनुते सत्रियमग्निं चिन्वानः कमग्निं चिनुते सावित्रमग्निं चिन्वानः कमग्निं चिनुते नाचिकेतमग्निं चिन्वानः कमग्निं चिनुते वैश्वसृजमग्निं चिन्वानः कमग्निं चिनुते उपानुवाक्यमाशुमग्निं चिन्वानः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वान इति वृषा वा अग्निः वृषाणौ सग्स्फालयेत् हन्येता अस्य यज्ञः तस्मान्नानुषज्यः सोत्तरवेदिषु क्रतुषु चिन्वीता उत्तरवेद्यागिष्यग्निश्चीयते प्रजाकामश्चिन्वीता प्राजापत्यो वा एषोऽग्निः प्राजापत्याः प्रजाः प्रजावान् भवति य एवं वेद पशुकामश्चिन्वीता संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निं चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वीता आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेद आमयावी चिन्वीता आपो वै भेषजं भेषजमेवास्मै करोति सर्पमायुरेति अभिचरग्श्चिन्वीता वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति स्तृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवर्चसकामः स्वर्गकामश्चिन्वीता एतावद्वा वा आस्ति यावदेतत् यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वर्षति न धावेत् अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमूत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यं वाधितिष्ठेत् एतस्याग्नेरनभ्यारोहाय न कूर्मस्याश्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निं चिनुते य उचैनमेवं वेद इमानुकं भुवनासीषधेम इन्द्रश्च विश्वे च देवाः यज्ञं च नस्तन्वं च प्रजां च आदित्यैरिन्द्रः सहसीषधातु आदित्यैरिन्द्रः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादीन् दुःखनिधनान् प्रतिमुञ्चस्व स्वां पुरं मरीचयस्वायं भुवाः ये शरीरण्यकल्पयन् ते ते देहं कल्पयन्तु मा च ते ख्यास्मतीरिषत् उत्तिष्ठतमा स्वप्त अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तृप्तासः सूर्येण सयुजोषसः युवासुवासाः अष्टाचक्रानवद्वारा देवानां पूरयोध्या तस्यागं हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः
यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः बिभ्राजमानागं हरिणीं यशसा सम्परिवृतां पुरगं हिरण्मयीं ब्रह्मा विवेशा पराजिता पराङेत्यज्यामयी पराङेत्यनाशकी इह चामुत्र चान्वेति विद्वान् देवासुरानुभयान् यत्कुमारी मन्द्रयते यद्योषिद्यत्पतिव्रता अरिष्टं यत्किञ्च क्रियते अग्निस्तदनुवेधति अश्रुता सश्च यज्वानो येऽप्ययज्वनः पर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्च ऋषिभिरदात् प्रश्निभिः अपेतवीतविच सर्पतातः ये त्रस्थपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तम् यमो ददात्ववसानमस्मै नृमुनन्तु नृपात्वर्यः अकृष्टा ये च कृष्टजाः कुमारीषु कनीनीषु जारिनीषु च ये हिताः रेतः पीता आण्डपीताः अङ्गारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्मविलभम् पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसां कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं पुत्रानापो देवीरिहाहिता ईर्ष्णीं गृध्रशीर्ष्णीं च अपेतो निरृतिगं हथः परिबाधग्श्वेतकुक्षं निजङ्घगं शबलोदरं सतान् वाच्यायया सह अग्नेनाशय सन्दृशः ईर्ष्यासूये बुभुक्षां मन्युं कृत्याञ्च दीधिरे तथेन किगुं शुकावता अग्नेनाशय सन्दृशः पर्जन्याय प्रगायत दिवस्पुत्राय मीढुषे स नो यवसमिच्छतु इदं वचः पर्जन्याय स्वराजे हृदो अस्त्वन्तरन्तद्युयोत मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुपिप्पला ओषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्पतां पर्जन्यः पुरुषीणां पुनर्मामयित्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमात् पुनर्द्रविणमयितुमात् यन्मेद्यरेतः पृथिवीमस्कान् यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वर्चसे यन्मे रेतः प्रसिच्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अभ्यस्तिरोधा जायत तव वैश्रवणः सदा तिरोधे हि सपत्नान्नः ये अपोष्णन्ति केचन त्वाष्ट्रीं मायां वैश्रवणः रथगं सहस्रबन्धुरं पुरुश्चक्रगं सहस्राश्वम् आस्थायायाहिनो बलिं यस्मै भूतानि बलिमावहन्ति धनङ्गावो हस्ति हिरण्यमश्वान् असामसुमतौ यज्ञियस्य श्रियं बिभ्रतोन्नमुखीं विराजम् सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ सतद्वाट्टारगमन्तात् सगंहार्यन्नगरन्तव इति मन्त्राः कल्पोत ऊर्ध्वं यदि बलिगंहरेत् हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अथ बलिगंहृत्वोपतिष्ठेत
क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयग्स्मः नमस्ते अस्तु मामाहि गुंसीः अस्मात् प्रविश्यान्नमद्धीति अथ तमग्निमादधीत यस्मिन्नेतत्कर्म प्रयुञ्जीत तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भुवस्वः सर्वेषां लोकानामाधिपत्ये सीदेति अथ तमग्निमिन्धीत यस्मिन्नेतत्कर्म प्रयुञ्जीत तिरोधा भूस्वाहा तिरोधा भुवस्वाहा तिरोधा स्वस्वाहा तिरोधा भूर्भुवस्वस्वाहा यस्मिन्नस्य काले सर्वा आहुतिर्हुता भवेयुः अपि ब्राह्मणमुखीनाः तस्मिन्नह्नः काले प्रयुञ्जीत परः सुप्तजनाद्वेपि मास्मप्रमाद्यन्तमाध्यापयेत् सर्वार्थाः सिद्ध्यन्ते य एवं वेद क्षुध्यन्निदमजानता सर्वार्था न सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तर्हृदये श्रितः तस्मा इममग्रपिण्डं जुहोमि समे एर्थान् मा बिबधीत् मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागं शतधाहि समाहितासो सहस्रधायसं शिवानः शन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती माते व्योमसन्दृशि संवत्सरमेतद्व्रतं चरेत् द्वौ वा मासौ नियमः समासेन तस्मिन् नियमविशेषाः त्रिश्रवणमुदकोपस्पर्शी चतुर्थकालपानभक्तः स्यात् अहरहर्वा भैक्षमश्नीयात् औदुम्बरीभिः समिद्भिरग्निं परिचरेत् पुनर्मामयित्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीत असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाः का अण्डऋषयः अरण्येऽधीयीरन् भद्रं कर्णेभिरिति द्वेजपित्वा महानाम्नीभिरुदकगं सग्स्पर्श्य तमाचार्यो दद्यात् शिवानः शन्तमेत्योषधीरा लभते सुमृडीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणा कगुं संवासश्च क्षौमम् अन्यद्वा शुक्लं यथा शक्ति वा एवग्स्वाध्यायधर्मेण अरण्ये धीयीत तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 तृतीयात् पुरुषात् सोमं न पिबति इन्द्राग्नि इति इन्द्र अग्नि एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति
तौ एव अस्मै सोमपीठमिति सोमपीठं प्रेति यच्छतः उपेति एनम् सोमपीठ इति सोमपीठः नमति यत् ऐन्द्रः भवति इन्द्रियं वै सोमपीठ इति सोमपीठः इन्द्रियम् एव सोमपीठमिति सोमपीठम् अवेति रुन्धे यत् आग्नेयः भवति आग्नेयः वै ब्राह्मणः स्वाम् एव देवताम् अनुसमिति तनोति पुनरुत्सृष्ट इति पुनः उत्सृष्टः भवति पुनरुत्सृष्ट इति पुनः उत्सृष्टः इव हि एतस्य सोमपीठ इति सोमपीठः समृद्ध्या इति समृद्ध्यै ब्राह्मणस्पत्यमिति ब्राह्मणः पत्यं तु परम् एति लभेत अभिचरन् नित्यभिचरन् ब्रह्मणः पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तस्मै एव एनम् एति वृष्यति ताजक आर्तिम् एति ऋच्छति तु परः भवति क्षुरपविरिति क्षुरपविः वै एषा लक्ष्मी यत् तु परः समृद्ध्या इति समृद्ध्यै स्भ्यः यूपः भवति वज्रः वै स्भ्यः वज्रम् एव अस्मै प्रेति हरति शरमयमिति शरमयम् बर्हिः शृणाति एव एनम् वैभीदकः युद्मः भिनत्ति एव एनम् बार्हस्पत्यं शितिपृष्ठमिति शितिपृष्ठम् एति लभेत ग्रामकाम इति ग्रामकामः यः कामयेत पृष्ठं समानानां स्याम् इति बृहस्पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनम् पृष्ठं समानानां करोति ग्रामी एव भवति शितिपृष्ठ इति शितिपृष्ठः भवति बार्हस्पत्यः हि एषः देवतया समृद्ध्या इति समृद्ध्यै पौष्णं श्यामम् एति लभेत अन्नकाम इत्यन्नकामः अन्नं वै पूषा पूषणम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै अन्नं प्रेति यच्छति अन्नाद इत्यन्न अदः भवति श्यामः भवति एतत् वै अन्नस्य रूपं समृद्ध्या इति समृद्ध्यै मारुतं प्रश्निम् एति लभेत अन्नकाम इत्यन्नकामः अन्नं वै मरुतः मरुतः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै सजातानिति सजातान् प्रेति यच्छति ग्रामे अन्नकाम इत्यन्नकामः अन्नं वै मरुतः मरुतः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्न अदः एव भवति प्रश्निः भवति एतत् वै अन्नस्य रूपं समृद्ध्या इति समृद्ध्यै ऐन्द्रम् अरुणम् एति लभेत इन्द्रियकाम इति इन्द्रियकामः इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् इन्द्रियं दधाति इन्द्रियावी एव भवति अरुणः भ्रूमानिति भ्रूमान् भवति एतत् वै इन्द्रस्य रूपं समृद्ध्या इति समृद्ध्यै सावित्रम् उपध्वस्तमित्युपध्वस्तम् एति लभेत सनिकाम इति सनिकामः सविता वै प्रसवानामिति प्रसवानाम् ईशे सवितारम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै सनिं प्रेति सुपति दानकामा इति दानकामाः अस्मै प्रजा इति प्राजाः भवन्ति उपध्वस्त इत्युपध्वस्तः भवति
सावित्रः हि एषः देवतया समृद्ध्या इति समृद्ध्यै वैश्वदेवमिति वैश्वदेवं बहुरूपमिति बहुरूपम् एति लभेत अन्नकाम इत्यन्नकामः वैश्वदेवमिति वैश्वदेवं वै अन्नं विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्न अदः एव भवति बहुरूप इति बहुरूपः भवति बहुरूपमिति बहुरूपं हि अन्नं समृद्ध्या इति समृद्ध्यै वैश्वदेवमिति वैश्वदेवं बहुरूपमिति बहुरूपम् एति लभेत ग्रामकाम इति ग्रामकामः वैश्वदेव इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातानिति सजातान् प्रेति यच्छन्ति ग्रामी एव भवति बहुरूप इति बहुरूपः भवति बहुदेवत्य इति बहुदेवत्यः हि एषः समृद्ध्या इति समृद्ध्यै प्राजापत्यमिति प्राजापत्यं तु परम् एति लभेत यस्य अज्ञातमित्यनाज्ञातम् इव ज्योक् आमयेत् प्राजापत्य इति प्राजापत्यः वै पुरुषः प्रजापतिरिति प्रजापतिः खलु वै तस्य वेद यस्य अनाज्ञातमित्यनाज्ञातम् इव ज्योक् आमयति प्रजापतिमिति प्रजापतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं तस्मात् श्रामात् मुञ्चति तु परः भवति प्राजापत्य इति प्राजापत्यः हि एषः देवतया समृद्ध्या इति समृद्ध्यै वषट्कार इति वषट्कारः वै गायत्र्यै शिरः अच्छिनत् तस्यै रसः परेति अपतत् तं बृहस्पतिः उपेति अगृह्णात् सा शितिपृष्ठेति शितिपृष्ठा वशा अभवत् यः द्वितीयः परापतदिति परा अपतत् तं मित्रावरुणाविति मित्रावरुणौ उपेति अगृह्णीता अंसा द्विरूपेति द्विरूपा वशा अभवत् यः तृतीयः परापतदिति परा अपतत् तं विश्वे देवाः उपेति अगृह्णन् सा बहुरूपेति बहुरूपा वशा अभवत् यः चतुर्थः परापतदिति परा अपतत् सः पृथिवीं प्रेति अविशत् तं बृहस्पतिः अभीति अगृह्णात् अस्तु एव अयं भोगाय इति सः उक्षवश इति उक्षवश इत्युक्षवशः समिति अभवत् यः लोहितं परापतदिति परा अपतत् तत् रुद्रः उपेति अगृह्णात् सा रौद्री रोहिणी वशा अभवत् बार्हस्पत्यां शितिपृष्ठामिति शितिपृष्ठाम् एति लभेत ब्रह्मवर्चस काम इति ब्रह्मवर्चस कामः बृहस्पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति छन्दसा वै एषः रसः यत् वशा रसः इव खलु वै ब्रह्मवर्चसमिति ब्रह्मवर्चसं छन्दसाम् एव रसेन रसं ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे मैत्रावरुणीमिति मैत्रावरुणीं द्विरूपामिति द्विरूपाम् एति लभेत वृष्टिकाम इति वृष्टिकामः मैत्रं वै अहः वारुणी रात्रिः अहोरात्राभ्यामित्यहः रात्राभ्यां खलु वै पर्जन्यः वर्षति मित्रावरुणाविति मित्रावरुणौ एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मै अहोरात्राभ्यामित्यहः रात्राभ्यां पर्जन्यं वर्षयतः छन्दसां वै एषः रसः यत् वशा रसः इव खलु वै
वृष्टिः छन्दसाम् एव रसेन रसं वृष्टिम् अवेति रुन्धे मैत्रा वरुणीमिति मैत्रा वरुणीं द्विरूपामिति द्विरूपाम् एति लभेत प्रजाकाम इति प्रजाकामः मैत्रं वै अहः वारुणी रात्रिः अहोरात्राभ्यामित्यहः रात्राभ्यां खलु वै प्रजा इति प्राजाः प्रेति जायन्ते मित्रा वरुणाविति मित्रा वरुणौ एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मै अहोरात्राभ्यामित्यहः रात्राभ्यां प्रजामिति प्राजां प्रेति जनयतः छन्दसां वै एषः रसः यत् वशा रसः इव खलु वै प्रजेति प्राजां छन्दसाम् एव रसेन रसं प्रजामिति प्राजाम् अवेति रुन्धे वैश्वदेवीमिति वैश्वदेवीम् बहुरूपामिति बहुरूपाम् एति लभेत अन्नकाम इत्यन्नकामः वैश्वदेवमिति वैश्वदेवं वै अन्नं विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्न अदः एव भवति छन्दसां वै एषः रसः यत् वशा रसः इव खलु वै अन्नं छन्दसाम् एव रसेन रसम् अन्नम् अवेति रुन्धे वैश्वदेवीमिति वैश्वदेवीम् बहुरूपामिति बहुरूपाम् एति लभेत ग्रामकाम इति ग्रामकामः वैश्वदेवा इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातानिति सजातान् प्रेति यच्छन्ति ग्रामी एव भवति छन्दसा वै एषः रसः यत् वशा रसः इव खलु वै सजाता इति सजाताः छन्दसाम् एव उपेति धावति ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागिस्तेजस्वानातपग्गिस्तपन्नभितपन् रोचनो रोचमानः शोभन शोभमानः कल्याणः
रौद्रीं रोहिणीम् एति लभेत अभिचरन्नित्यभिचरन् रुद्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तस्मै एव एनम् एति वृष्टति ताजक आर्तिम् एति ऋच्छति रोहिणी भवति रौद्री हि एषा देवतया समृद्ध्या इति समृद्ध्यै स्फ्यः यूपः भवति वज्रः वै स्फ्यः वज्रम् एव अस्मै प्रेतिहरति शरमयमिति शरमयम् बर्हिः श्लृणाति एव एनम् वैभीदकः इद्मः भिनत्ति एव एनम् असौ आदित्यः नावीति अरोचत तस्मै देवाः प्रायश्चित्तिम् ऐच्छन् तस्मै एतां सौरीं श्वेतां वशाम् एति अलभन्त तया एव अस्मिन् रुचम् अदधुः यः ब्रह्मवर्चस काम इति ब्रह्मवर्चसा कामः स्यात् तस्मै एतां सौरीं श्वेतां वशाम् एति लभेत अमुम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति वैलुवः यूपः भवति असौ वै आदित्यः यतः अजायत ततः बिल्वः उदिति अतिष्ठत् स योनीति सा योनी एव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे ब्राह्मणस्पत्यामिति ब्राह्मणः पत्याम् बभ्रुकर्णीमिति बभ्रुकर्णीम् एति लभेत अभिचरन्नित्यभिचरन् वारुणम् दशकपालमिति दशकपालम् पुरस्तात् निरिति वपेत् वरुणेन एव भ्रातृव्यम् ग्राहयित्वा ब्रह्मणा स्तृणुते बभ्रुकर्णीति बभ्रुकर्णी भवति एतत् वै ब्रह्मणः रूपम् समृद्ध्य इति समृद्ध्यै स्फ्यः यूपः भवति वज्रः वै स्फ्यः वज्रम् एव अस्मै प्रेतिहरति शरमयमिति शरामयम् बर्हिः श्लृणाति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ఏమమ్మ అలమేల్ మంగ నాచారమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమ్మి ఇంట నలరు కొమ్మ Oh